धरा उवाच भगवन्परमेशान भक्तिरव्यभिचारिणी प्रारब्धं भुज्यमानस्य कथं भवति हे प्रभो। भगवन्परमेशान भक्तिरव्यभिचारिणी प्रारब्धं भुज्यमानस्य कथं भवति हे प्रभो। विष्णुर्वाच प्रारब्धं भुज्यमानोऽपि गीताभ्याससरस्तत् सदा समुक्तः स सुखी लोके कर्मणा नोपलिप्यते। महापापादिपापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति नलिनीदलमम्भसा। गीतायाः पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै सर्वे देवैश्च ऋषयो योगिनः पन्नगाश्च ये गोपाला गोपिका वापि नारदोद्धव पार्षदाः सहाया जायते शीघ्रं यत्र गीता प्रवर्तते यत्र गीता विचारश्च पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वी निवसामि सदैव हि। गीताश्रयोऽहं तिष्ठामि गीता मे चोत्तमं गृहं गीताज्ञानमुपाश्रित्य त्रीन् लोकान् पालयाम्यहं। गीता मे परमा विद्या ब्रह्मरूपा न संशयः अर्धमात्राक्षरा नित्या स्वनिर्वाच्य पदात्मिका चिदानन्देन कृष्णेन प्रोक्त्वा स्वमुक्तोऽर्जुनं वेदत्रयी परानन्दा तत्त्वार्थज्ञानमञ्जसा योऽष्टादश जपेन्नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं च सलभते ततो याति परं पदं पारे समर्थसम्पूर्णे तदर्थं पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः। त्रिभागं पठमानस्तु गङ्गास्नानं फलं लभेत् षडंसं जपमानस्तु सोमयागफलं लभेत् एकाध्यायन्तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेश्चिरम्। अध्यायश्लोकपादं वा नित्यं यः पठते नरः स याति नरतां यावन्मनुकालं वसुन्धरे। गीतायाः श्लोकदशकं सप्तपञ्चचतुष्टयं द्रौत्रीनेकं तदर्धं वा श्लोकानां यः पठेन्नरः चन्द्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवं। गीतापाठसमायुक्तो मृतो मानुषतां व्रजेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमां। गीतेक्षचार संयुक्तो प्रियमाणो गतिं लभेत् गीतार्थश्रवणासक्तो महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुनाम सह मोदते। गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तस्य विज्ञेयो देहान्ते परमं पदं। गीतामाश्रित्य बहवो भुभुजो जनकादयः निर्धूतकल्मषालोके गीतायाताः परं पदं। गीतायाः पठनं कृत्वा महात्मं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव हृतः। एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। महात्म्यमेतद्गीता या मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत् इति गीतामहत्यं सम्पूर्णम्।